ईश्वराय नमः। अथ स्तवचिन्तामणि तृतीयश्लोकः। प्रसरद्बिन्दुनादाय शुद्धामृतमयात्मने नमोऽनन्तप्रकाशाय शङ्करक्षीरसिन्धवे। प्रसरद्बिन्दुनादाय शुद्धामृतमयात्मने नमोऽनन्तप्रकाशाय शङ्करक्षीरसिन्धवे। अन्वयः एवं वर्तते। प्रसरद्बिन्दुनादाय शुद्धामृतमयात्मने अनन्तप्रकाशाय शङ्करक्षीरसिन्धवे नमः। समासः एवं वर्तते। अत्र चत्वारि समस्तपदानि सन्ति। प्रसरद्बिन्दुनादाय, बिन्दुश्च नादश्च बिन्दुनादौ द्वन्द्वसमासः। प्रसरन्तो बिन्दुनादो यस्य सः प्रसरद्बिन्दुनादः तस्मै एतत् बहुव्रीहिसमासः। शुद्धामृतमयात्मने, शुद्धञ्च यत् अमृतं शुद्धामृतं कर्मधारयः समासः। शुद्धामृतमयः आत्मा यस्य सः शुद्धामृतमयात्मा तस्मै एतत् बहुव्रीहिसमासः। अनन्तप्रकाशाय, न अन्तः अनन्तः, नञ् तत्पुरुषसमासः। अनन्तः प्रकाशः यस्य सः अनन्तप्रकाशः तस्मै एतत् बहुव्रीहिसमासः। शङ्करक्षीरसिन्धवे, शङ्करोतीति शङ्करः उपपद तत्पुरुषसमासः। क्षीरस्य सिन्धुः क्षीरसिन्धुः, क्षीरः अस्ति दुग्धं। क्षीरस्य सिन्धुः क्षीरसिन्धुः षष्ठी तत्पुरुषसमासः। शङ्कर एव क्षीरसिन्धुः शङ्करक्षीरसिन्धुः रूपककर्मधारय समासः। तस्मै शङ्करक्षीरसिन्धवे। इदानीं गूढानां पदानाम् अर्थः। अस्मिन् श्लोके क्षेमराजेन शिवस्य विश्वसर्जनसंहारो अवरोह आरोह क्रमो वर्णयति। शङ्करक्षीरसिन्धवे। शं करोति इति शङ्करः नाम भगवान्। शं किमस्ति? परमकल्याणम् अथवा पराद्वयप्रथारूपं श्रेयः। शम नाम परमकल्याणम्। सः परमेश्वरः शं करोति इति शङ्करः नाम भगवान्। सः परमेश्वरः स्वच्छत्वप्रकाशघनत्व आह्लादकत्वादिगुणैः क्षीरसमुद्रः इव अस्ति। शं करोति इति शङ्करः नाम परमात्मा। सः एव स्वच्छत्वप्रकाशघनत्व आह्लादकत्वादिगुणैः क्षीरसमुद्रः इव अस्ति। क्षीरसमुद्रे एते गुणाः सन्ति। स्वच्छत्वमस्ति, प्रकाशघनत्वमस्ति, आह्लादकत्वमपि अस्ति। नमः। अत्र नमः इत्यस्य पारिभाषिकार्थः अस्ति शरीरादि अहङ्कारस्य प्रविभावयुक्त्या नाम नम्रभावेन तस्मिन् शिवतत्त्वे समाविशामः। प्रसरद्बिन्दुनादाय, प्रसरन्तो सदाशिवतत्त्वात् आरभ्य जडवेद्यपर्यन्तं प्रस्फुरन्तो बिन्दुनादो यस्य। अत्र बिन्दु किमस्ति, नादः किमस्ति? अत्र क्षेमराजः वर्णयति। बिन्दुः अस्ति ज्ञानशक्तिः, नादः अस्ति क्रियाशक्तिः। बिन्दोः सामान्य अर्थः वर्तते केन्द्रः, केन्द्रम् अथवा सूक्ष्मम् एकं लघु बिन्दु यथा अनुस्वारः अस्ति। तो एतत् ज्ञानशक्तिं द्योतयति। यथा अहं जानामि, तो सर्वं यत् ज्ञानं वर्तते तत् एकस्मिन् केन्द्रे केन्द्रितं भवति। अहमिति केन्द्रे सर्वज्ञानं केन्द्रितं भवति। अतः ज्ञानशक्तेः सङ्केतः अस्ति बिन्दुः। नादः अस्ति क्रियाशक्तिः। नादस्य सामान्यः अर्थः वर्तते कम्पनम् अथवा ध्वनिः।
तु यथा ध्वनिः सर्वत्र प्रसरति, कार्यं करोति, क्रिया करोति, कम्पनं भवति, तथैव क्रियाशक्तिः अपि वर्तते। अतः नादः क्रियाशक्तिं द्योतयति। एतयोः क्रियाशक्त्योः सामरस्येन एव परमेश्वरः सदाशिव ईश्वर विद्या माया कञ्चुक अन्तःकरण इन्द्रियविषयपर्यन्तं प्रपञ्चरूपेण प्रसरति। यथा ध्वनिः प्रसरति बिन्दुना सह, तथैव एतयोः सामरस्येन परमेश्वरः एव प्रपञ्चरूपेण प्रसरति। एतत् वस्तुतः अस्ति अवरोहक्रमः। यत्र उपरिष्ठात् अधः गच्छामः। तथा च पुनः विषयान् इन्द्रियेषु इन्द्रियाणि अन्तःकरणे विलाप्य स्वस्मिन्नेव समावेशयति, तदस्ति आरोहक्रमः। विषयाः इन्द्रियेषु, इन्द्रियाणि च अन्तःकरणे प्रविशन्ति, अन्तःकरण च परमेश्वरे प्रविशति। एतदस्ति आरोहक्रमः। एतद् निरन्तरं चलति। इयमेव शिवस्य अवरोहारोहदोलाकेलिः। एषा एव शिवस्य अवरोह आरोह क्रीडा वर्तते। एतद् निरन्तरं चलति। शुद्धामृतमयात्मने एवं विश्वरूपेण वैचित्र्यं नानात्वं गृहीत्वापि यः भगवान् स्वरूपेण शुद्धः परमानन्दरससारः अमृतमयः एव तिष्ठति, तस्य पूर्णत्वं न खण्ड्यते इति आशयः। अनन्तप्रकाशाय देशकालाकारैः अपरिच्छिन्नः प्रकाशः यस्य सः तस्मै, यतः सर्वोऽपि प्रपञ्चः तस्य प्रकाशात्मकः एव अस्ति। प्रकाशात् पृथक् किमपि नास्ति। यदि प्रकाशात् पृथक् किमपि वर्तते तर्हि तत् न प्रकाशेत्। अतः यदि न प्रकाशेत् चेत् न सम्भवति एव। अतः एतेन सिद्धः भवति यत् सर्वोऽपि प्रपञ्चः तस्य प्रकाशात्मकः एव भवितुं शक्नोति। श्लेषध्वनिः। अत्र अस्मिन् श्लोके विशेषं वदामः। क्षीरसमुद्रपक्षे श्लेषः। क्षीरसमुद्रः एषः श्लोकः यथा शिवस्य गुणगानं करोति, तथैव क्षीरसमुद्रस्य अपि उत्तमं रूपेण वर्णनं करोति। क्षीरसमुद्रः अत्र शिवस्य प्रतिनिधिरूपेण स्वीक्रियते। कथं वयं पश्यामः। यथा शिवपक्षे अस्य श्लोकस्य अर्थः अस्ति, तथैव क्षीरसागरपक्षे अपि अस्ति। यः क्षीरसमुद्रः प्रसरद्भिः जलबिन्दुभिः पुनः कल्लोलनादैः नाम तरङ्गाणां ध्वनिभिः च युक्तः अस्ति, यः शुद्धः सुसितः श्वेतवर्णीयः अमृतमयः तथा च अनन्तस्य नागराजस्य शेषनागस्य प्रकाशनेन युक्तः अस्ति, तस्मै नमः। क्षीरसमुद्रः कीदृशः अस्ति। क्षीरसमुद्रः प्रसरद्भिः जलबिन्दुभिः कल्लोलनादैः युक्तः अस्ति। पुनश्च सः एव अमृतमयः, पुनः अनन्तप्रकाशमयः अपि अस्ति, तथैव शिवः अपि अस्ति। अतः क्षीरसमुद्रे अपि वयं श्लेषं स्वीकर्तुं शक्नुमः। अन्यः श्लेषध्वनिः वर्तते यत् स्तोत्रकारस्य पारिवारिकवर्णनम् अस्मिन् श्लोके, पुनश्च प्रथमे श्लोके, द्वितीये श्लोके च वर्तते। टीकायाः अन्ते क्षेमराजेन एका अतीव रोचका आख्यायिका दत्ता अस्ति। भट्टनारायणस्य यः ग्रन्थकारः अस्ति अथवा स्तोत्रकारः अस्ति, तस्य परिवारे सर्वेषां नामानि एतेषु त्रिषु श्लोकेषु श्लेषरूपेण गुम्फितानि सन्ति। यथा प्रथमश्लोके अस्ति परमेश्वरः इति पदं। परमेश्वरः अत्र स्तोत्रकारस्य भट्टनारायणस्य पितामहः अपि अस्ति, पितामहस्य नाम अपि अस्ति। अपराजितः द्वितीये श्लोके वयं दृष्टवन्तः, सः अस्ति भट्टनारायणस्य पितुः नाम।
श्रीदया अस्ति भट्टनारायणस्य मातुः नाम। शङ्करः अस्ति ज्येष्ठभ्रातुः नाम। एवं चतुर्णां परिवारीजनानां नामानि त्रिषु श्लोकेषु अत्र विद्यमानानि सन्ति। अतः भाष्यदृष्ट्या परमेश्वरस्य स्तुतिः अस्ति, किन्तु श्लेषमर्यादया अत्र स्वगुरूणां परमेश्वराभेदभाजां स्वपरिवारजनानां स्तुतिरपि वर्तते एव। इदानीं श्लोकस्य तात्पर्यम्। हे परमेश्वर, भवान् क्षीरसागर इव अतीव शुद्धः परमानन्दमयः च अस्ति। भवान् स्वस्य ज्ञानशक्त्या क्रियाशक्त्या च बिन्दुनादाभ्याम् इदं सम्पूर्णं जगत् सृजति, पालयति, पुनः स्वस्मिन्नेव लीनं करोति। यद्यपि भवानेव जीवरूपेण जडप्रपञ्चरूपेण च सर्वासु दिक्षु प्रसरति, विस्तारं प्राप्नोति, तथापि भवतः मूलस्वरूपे कापि न्यूनता न आगच्छति। एतावन्तं प्रपञ्चं सृष्ट्वापि भवान् सर्वदा पूर्णः, अविकारी, अन्तःप्रकाशरूपः च तिष्ठति। तादृशाय कल्याणकारिणे शङ्कराय, जगत्स्रष्टृ परमानन्दस्वरूपाय परमशिवाय मम नमस्कारः अस्तु। अर्थात् अहं स्वस्य अहङ्कारं त्यक्त्वा तस्मिन् शिवे एव समाविशामि। ईश्वराय नमः।